वेदान् पुराण निवहानपि वेदान् पुराण निवहानपि सर्वविद्याः सर्वविद्याः कुर्वन् निजाननगणाश्च कुर्वन् निजाननगणाश्च चतुराननोऽसौ चतुराननोऽसौ पुत्रेषु तेषु विनिधायस पुत्रेषु तेषु विनिधायस सर्गवृद्धिं सर्गवृद्धिं आप्राप्नुवंस्तव आप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् पदाम्बुजमाश्रितोऽभूत् Now again let us repeat. वेदान् पुराणनिवहानपि वेदान् पुराणनिवहानपि सर्वविद्याः सर्वविद्याः कुर्वन् निजाननगणाश्च कुर्वन् निजाननगणाश्च चतुराननोऽसौ चतुराननोऽसौ पुत्रेषु तेषु विनिधायस पुत्रेषु तेषु विनिधायस सर्गवृद्धिं सर्गवृद्धिं आप्राप्नुवंस्तव आप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् पदाम्बुजमाश्रितोऽभूत् Now let us sing line by line, slowly. वेदान् पुराणनिवहानपि सर्वविद्याः वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन् निजाननगणाश्च चतुराननोऽसौ कुर्वन् निजाननगणाश्च चतुराननोऽसौ पुत्रेषु तेषु विनिधायस सर्गवृद्धिं पुत्रेषु तेषु विनिधायस सर्गवृद्धिं आप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् आप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् Now again let us repeat line by line, slowly. वेदान् पुराणनिवहानपि सर्वविद्याः वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन् निजाननगणाश्च चतुराननोऽसौ कुर्वन् निजाननगणाश्च चतुराननोऽसौ पुत्रेषु तेषु विनिधायस सर्गवृद्धिं पुत्रेषु तेषु विनिधायस सर्गवृद्धिं आप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् आप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् Now let us sing the full sloka slowly.
वेदान् पुराण निवहानपि सर्वविद्याः कुर्वन् निजाननगणाश्च चतुराननोऽसौ पुत्रेषु तेषु विनिधायस सर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितो भूत्। नौ अगेन लेट अस रिपीट द फुल श्लोका स्लोली। वेदान् पुराण निवहानपि सर्वविद्याः कुर्वन् निजाननगणाश्च चतुराननोऽसौ पुत्रेषु तेषु विनिधायस सर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितो भूत्। नौ लेट अस प्रैक्टिस हाउ वी शुड सिंग इन द पारायणम्स। दिस वर्षन विल बी लिटिल बिट फास्टर। ओके। वेदान् पुराण निवहानपि सर्वविद्याः कुर्वन् निजाननगणाश्चतुराननोऽसौ पुत्रेषु तेषु विनिधायस सर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितो भूत्। सर्वत्र गोविन्दनाम सङ्कीर्तनम्। गोविन्द गोविन्द गुरुवायूरप्पा चरणम्।